आनो भद्राः क्रतवो यन्तु विश्वतो दग्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्बृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मदर्रजूयतां देवानां रातिरभिनो निवर्तताम् देवानां सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भवं मित्रमदितिं दक्षमस्रधम् अर्यमणं वरुणं सोममश्विना सरस्वती नः सुभगामयस्करत तन्नो वातमयो भवातु भेषजं तन्माता पृथिवी तत्पिताद्योः तग्रावाणः सोमसुतमयो भवस्तदश्विना शृणुतं धिष्ण्यायुवम् तमीशानं जगतस्तस्थु शश्वतिं धियं जिन्वमवसेहुमहे वयम् पूषा नो यथा वेदसामसद्वृधे रक्षिता वायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्य अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु वृषदश्वा मरुतः कृष्णिमातरः शुभं यावानो विदथेषु जग्मयः अग्निजिह्वामनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निहा भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षमर्यजत्राः स्थिरैरङ्गैस्तुष्टुमांसस्तनोभिर्व्यशेम देवहितं यदायुः शतमिन्नु शरदो अन्त्यदेवायत्रा नश्चक्राजरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरुषतायुर्गन्तोः अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्च जना अदितिर्जातमदितिर्जनित्वम्।